श्रीगुरुभ्यो नमः श्रीनन्दनन्दनाष्टकं सुचारुवक्त्रमण्डलं सुकर्णरत्नकुण्डलं सुचच्चिताङ्गचन्दनं नमामि नन्दनन्दनं सुदीर्घनेत्रपङ्गजं सिखि सिखण्डमूर्धजम् अनन्तकोटिमोहनं नमामि नन्दनन्दनं सुनासिकाग्रमौक्तिकं स्वच्छदन्तपङ्क्तिकम् नवाम्बुदाङ्गचिक्कणं नमामि नन्दनन्दनं वेणुरञ्जितं गतिः करीन्द्रगञ्जितं दुकूलपीतशोभनं नमामि नन्दनन्दनं त्रिभङ्गदेहसुन्दरं नखद्युतिस्सुधाकरम् अमूल्यरत्नभूषणं नमामि नन्दनन्दनं सुगन्ध अङ्गसौरभं उरोविराजिकौस्तुभं स्फुरत् श्रीवत्सलाञ्चनं नमामि नन्दनन्दनं वृन्दावनसुनागरं विलसानुगवासनं सुरेन्द्रगर्वमोचनं नमामि नन्दनन्दनं व्रजङ्गनासुनायकं सदा सुखप्रदायकं जगन्मनःप्रलोभनं नमामि नन्दनन्दनं శ్రీనందనందష్టకం పఠేద్శ్రద్ధయాన్వితరేద్వాబ్ధిస్తంగ్రియుంనందనందష్టకం శ్రీకృష్ణాస్దక్షరపద్రష్టం మాత్రహీనంభే తేవా నారాయణ నమోస్ నా ఈ ప్రయత్నం మీకు నచ్చినట్లయితే భక్తి అన్లిమిటెడ్ ఛానల్ని సబ్స్క్రైబ్ చేసుకుని మీ అభిప్రాయాలను కామెంట్స్ రూపంలో తెలియజేయండి